दशमस्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter. श्रीशुक उवाच भवानपि तत्रैव देवेन संयुतः पश्यन्निवसन् गोपान् इंद्रयागकृतोद्यमान् श्रीशुक उवाच भगवानपि तत्रैव बलदेवेन संयुतः अपश्यन् निवसन् गोपान् इन्द्रयागकृतोद्यमान् तदभिज्ञोऽपि भगवान् आत्मा सर्वदर्शनः तया वनतो पृच्छत् वृद्धानन्दपुरोगमान् तदभिज्ञोऽपि भगवान् सर्वात्मा सर्वदर्शनः प्रश्रया वनतो पृच्छत् वृद्धानन्दपुरोगमान् कामेऽपि तः कोऽयम् ब्रह्मोव उपागतः फलं कस्य च उद्देशः तेन वा साध्यते मखः तद्ब्रूहि महान् कामः यं शुश्रूषवे पितः योऽप्यं हि साधूनाम् यं सर्वात्मनामिह एतद्ब्रूहि महान् कामः मह्यं शुश्रूषवे पितः नहि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्य स्वपरदृष्टीनां क्रोधास्तविद्विषाम् अमित्रोदास्तविद्विषाम् उदासीनः अरिवद्वर्ज्य आत्मवत् सुहृदुच्यते अस्य स्वपरदृष्टीनाम् अमित्रोदास्तविद्विषाम् उदासीनः अविद्वर्ज्य आत्मवत् सुहृदुच्यते आत्मान्यात्मा च
कर्माणि ज्ञात्वा च कर्माणि ज्ञात्वा च कर्माणि योऽयम् अनुतिष्ठति जनोऽयम् अनुतिष्ठति जनोऽयम् अनुतिष्ठति कर्म सिद्धि स्यात् विदुषः कर्म सिद्धिः स्यात् विदुषः कर्म सिद्धिः स्यात् न अविदुषो भवेत् तथा न अविदुषो भवेत् तथा न अविदुषो भवेत् ज्ञात्वा च कर्माणि जनोऽयम् अनुतिष्ठति विदुषः कर्म सिद्धिः स्यात् तथा न अविदुषो भवेत् तथावत् क्रियायोगो तत्रावत् क्रियायोगो तां किं विचारितः भवतां किं विचारितः भवतां किं विचारितः लौकिकस्तन्मे अथवा लौकिकस्तन्मे अथवा लौकिकस्तन्मे ततः साधु मन्यता पृच्छतः साधु धन्यताम् पृच्छतः साधु धन्यताम् तत्र तावत् क्रियायोगो भवतां किं विचारितः अथवा लौकिकस्तन्मे पृच्छतः साधु धन्यताम् वाच नन्दोवाच तन्यो भगवानिन्द्रः पर्जन्यो भगवानिन्द्रः तस्यात्ममूर्तयः तस्यात्ममूर्तयः अभिवर्षन्ति भूतानां ते अभिवर्षन्ति भूतानाम् इदं जीवनं पयः पीडनं जीवनं पयः नन्दोवाच पर्जन्यो भगवानिन्द्रः मेघास्तस्यात्ममूर्तयः ते अभिवर्षन्ति भूतानाम् पीडनं जीवनं पयः तातवयमन्ये च तातवयमन्ये च पतिमीश्वरम् वामुचां पतिमीश्वरम् द्रव्यैः तत् रेतसा सिद्धैः द्रव्येतद्रेतसा सिद्धैः भजन्ते क्रतुभिर्नराः यन्ते क्रतुभिर्नराः तातवयमन्ये च वामुचां पतिमीश्वरम् द्रव्यैः तद्रेतसा सिद्धैः यन्ते क्रतुभिर्नराः शेषनेन उपजीवन्ति शेषेण उपजीवन्ति तर्कफलहेतवे मा पुष्कर पुरुषकाराणाम् पुंसां पुरुषकाराणाम् पर्जन्यः फलभावनः पर्जन्यः फलभावनः तच्छेषेण उपजीवन्ति त्रिवर्गफलहेतवे पुंसां पुरुषकाराणाम् पर्जन्यः फलभावनः एवं विसृजेत् धर्मम् एवं विसृजेत् धर्मम् पारम्पर्यागतं नरः पारम्पर्यागतं नरः अमाद्लोभ
कामाल्लोभाद्भयाद्वेषात् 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 सवैनाप्नोति शोभनम् सवैनाप्नोति शोभनम् सवैनाप्नोति शोभनम् यदेवं विसृजेत् धर्मम् पारम्पर्यागतं नरः कामाल्लोभाद्भयाद्वेषात् सवैनाप्नोति शोभनम् उवाच श्रीशुक उवाच श्रीशुक उवाच शम्यनन्दस्य निशम्यनन्दस्य येषां रजौकसाम् येषां रजौकसाम् तथान्येषां रजौकसाम् इन्द्राय मन्युं जनयन् इन्द्राय मन्युं जनयन् इन्द्राय मन्युं जनयन् परं प्राह केशवः करं प्राह केशवः करं प्राह केशवः श्रीशुक उवाच अथो निशम्यनन्दस्य तथान्येषां रजौकसाम् इन्द्राय मन्युं जनयन् करं प्राह केशवः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द